इंद्रस्तिष्ठतु जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतु कंठे पदमस्तिष्ठन्तु वक्रे सरस्वती तिष्ठतु नासिकयोर्वायुस्तिष्ठतु नयनयोश्चन्द्रादित्यो तिष्ठेताम् कर्मयोरश्विनौ तिष्ठेताम् ललाटे रुद्रास्तिष्ठन्तु मूर्ध्नि आदित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायाम् वामदेवस्तिष्ठतु पृष्ठे पिनाके तिष्ठतु गुरुदशूली तिष्ठतु आश्रयो शिवाशङ्करो तिष्ठेताम् सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वतो ज्वालाभाला परिवृतास्तिष्ठन्तु सर्वे श्वङ्गेषु सर्वा देवता यथास्थानम् तिष्ठन्तु माम् रक्षन्तु मम दह कुटुम्बम् रक्षन्तु मम यजमानकम् रक्षन्तु अग्निर्मे वाचुश्रितः वाग्हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणे वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणे सूर्य मे चक्षुश्रितः चक्षुर्हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणे चन्द्रमा मे मनदश्रितः मनो हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणे आपो मे रेतदश्रिताः रेतो हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणे पृथिवी मे शरीरे श्रिता शरीरकम् हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणे औषधवनस्पतयो मे लोमदश्रिताः लोमानि हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणे इन्द्रो मे बले श्रितः बलकम् हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणे पर्जन्यो मे मूर्धनि श्रितः मूर्धा हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणे ईशानो मे मन्यो श्रितः मन्युर्हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणे आत्मा आत्मनि श्रितः आत्मा हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणे पुनर्मात्मा पुनराजुरागात् पुनः प्राणः पुनराकोतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः एवं यथा लिङ्गानि मङ्गलम् स्पृश्य अधेनम् गन्धपुष्पाक्षतैरभ्यर्च्य आराधिता मनुष्यैस्त्वम् सिद्धैर्देवादिरादिभिः आराधिजामि भक्त्या त्वाम् माम् गृहाण महेश्वरः ओम भूर्भवस्वस्त्र्यम्बकम् यजामहे गन्धम् पुष्टिवर्धनम् पर्वारकमवन्धनान् मृत्योर्मुक्षीलमामृतात् आत्माभवन्तु हरगस्य चेतश्वेदैरश्वैः सागेतमद्भिः वाताजवैर्बलवद्भ्यर्मोजवयाय शीघ्रम् मम हव्याय शर्वोम् इति ईशान्यमावाह्य मण्डलान्तर्गतम् धर्मयम् राजमानवपुषम् स्तुतम् छन्ददीतिमखण्डविग्रहम् चिन्तयेन् मृधात्रदेवितम् शङ्करस्य चन्द्रशेखरगुणावीत्तमम् नीलकण्ठरौपाददेवम् तद्भवन्तु मम जन्मनि जन्मनि स्वामिन् सर्वजगन्नाथ यावत् पूजावतावकम् तावत् पम्प्रे भावेन विन्देऽस्मिन् सन्निधिम् कुरु देहो देवालयः सनातनः हिते विज्ञान निर्माल्यम् सोऽहम् भावेन पूजयेत् आवाहितो भव स्थापितो भव तन्मुखो भव तन्निहितो भव सन्निरुद्धो भव अपकुण्ठितो भव प्रदीदः ॐ सद्यो जातम् प्रपद्यामि आवाहयामि सत्योजाताय वै नमो नमः आसनं समर्पयामि भवे भवेन खाद्यं समर्पयामि भवे भवे भवमान्तस्यं समर्पयामि भवोद्भवाय नमः आचमने आचमनीयं समर्पयामि कामदेवाय नमः स्नानम् अस्य श्रीरुद्रस्य पृष्ठस्य अघोरर्षिः अनुष्ठुप्सङ्गः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्य एष रुद्रो देवता अग्निकृतः